एव करोति। अतः नचिकेता अपि तादृशः कश्चन। एवञ्च रैक्वः इति कश्चन, अयं कश्चन विशिष्टः। मम तु अस्य विषये अत्यन्तं किम् आदरः वा किञ्चित् विशिष्टभावना वर्तते। तत्र किमस्ति, मम तु इतिहासप्रवचनमस्ति। श्रुत्वा श्रुत्वा भवन्तः निद्रां न प्राप्नुवन्तु, अतः किञ्चित् कथामाध्यमेन एव वदामि। रैक्वः स तु तस्य विवरणम् एवं क्रियते। जानश्रुतिः इति कश्चन राजा आसीत्। सः ब्रह्मविद्यां प्राप्तुकामः, मम ब्रह्मविद्या स्यात्, ब्रह्मिष्ठः कश्चन ऋषिः अपेक्षितः इत्यादिकं तत्र चिन्तयति। कः ऋषिः अस्ति ब्रह्मविद्यां दद्यात् मम कृते। एवम् एकस्मिन् दिने सः शृणोति, एकः हंसः, पक्षिविशेषः तत्र कूजनं करोति, रैक्व रैक्व इति। तत्र राज्ञः मनसि एतद् आगच्छति, रै इति शब्दस्य धनम् इत्यर्थः। धनं कुत्र अस्ति? अपरः पक्षी वदति रैक्वे अस्ति। रैक्वः नाम ऋषि, तस्य सकाशे धनमस्ति। राजा एतस्य वचनस्य तात्पर्यं ज्ञातुम् इष्टवान्। अनन्तरं तात्पर्यम् एवं ज्ञातं, जगति सर्वे जनाः यद्यत् पुण्यकार्यं कुर्वन्ति सर्वमपि पुण्यं रैक्वः एव स्वीकरोति, तथा सः महात्मा वर्तते। एतत् श्रुत्वा जानश्रुतिः अनन्तरं रैक्वम् अन्विष्यन् गतः। एतादृशः महात्मा कथं स्यात्? एवं तत्र न्यूनातिन्यूनं किं काषाय वस्त्रधारी, तत्र विभूत्या शरीरं सर्वं तत्र आलिप्तं स्यात्, एतादृशः महात्मा स्यात् खलु। सः अन्विष्यन् गच्छति, गत्वा पश्यति एकं भग्नं शकटमस्ति, शकटं यानं। तस्य भग्नस्य शकटस्य अधः कश्चन जनः उपविष्टः। अत्यन्तं तत्र तस्य शरीरशुद्धतादिकं नास्ति। तत्र विवरणमस्ति, पामानं कण्डूयमानः, शरीरे तावत् चर्मरोगः तस्य वर्तते, चर्मरोगे सर्वदा कण्डूयनं करोति। तादृशः कश्चन दृष्टः, जनैः उक्तम् अयमेव रैक्वः। जानश्रुतिः चिन्तितवान्, कुत्र ब्रह्मविद्या अस्ति। अस्तु, जनैः उक्तं रैक्वः, गतवान्। तर्हि सः वदति रैक्वः, अरे शूद्र, यदि त्वं ब्रह्मविद्याम् इच्छसि तर्हि स्वकन्याः, राजकन्याः जहार, राजकन्याः आनय, अहं तव पुत्रीः परिणेष्यामि, तव पुत्रीभिः सह मम विवाहं कारयति चेत् ब्रह्मविद्यां दास्यामि, एवम् अन्यत् धनमानयतु इत्यादिकं बहु वदति। जानश्रुतिः आदौ तु अत्यन्तं कन्फ्यूस्ड् भवति। अनन्तरं सर्वम् आनयति। अनन्तरं रैक्वः तावत् उपदेशं करोति। तस्य वायुरेव संवर्गः इत्यादिकम् अस्ति। अस्तु, एवं शौनकः, अथर्वा, अंगिरा, नारदः, वरुणः तत्र आनन्दमीमांसा इत्यादिकं तेनैव प्रोक्तमस्ति। भृगुर्वै वारुणिः, भृगुः वरुणस्य पुत्रः। सः ब्रह्मज्ञानं स्वपितुः लब्धवान्, अतः वरुणः भृगुः। एवमपि प्रातस्मरणीयौ औपनिषदौ ऋषि। पुनश्च श्वेतकेतुः इति वर्तते, स एव तत्त्वमसि इति उपदेशं लब्धवान्। एवम् औपनिषदाः अन्ये अपि बहवः ऋषयः सन्ति। अस्तु, अनन्तरकाले पुराणेषु पश्यामश्चेत् वसिष्ठः, अयम् अत्यन्तं प्रमुखः अस्ति वेदान्तिषु। वसिष्ठप्रोक्तम् एकं पुस्तकं प्राप्यते, योगवासिष्ठ रामायणम् इति नाम्ना प्रसिद्धम्। तस्मिन् ग्रन्थे अद्वैतं प्रतिपाद्यते, रामं प्रति उपदिशति वसिष्ठः। तत्र अन्यत्र अध्यात्मरामायणे एवं श्रूयते, वसिष्ठः बहु तपस्यां कृतवान्।
ईश्वरस्य दर्शनं प्राप्तवान्। किमिच्छति भवान् इति ईश्वरः यदा पृष्टवान् स वदति त्वं मम शिष्यः भव इति अहम् इच्छामि। ईश्वरं वदति वसिष्ठः। अतः रामरूपेण यदा अवतारं प्राप्तवान् तदा वसिष्ठस्य शिष्यः अभवत् रामः इति अध्यात्मरामायणे एवं विवरणं प्राप्यते। अतः वसिष्ठः राममुद्दिश्य अद्वैततत्त्वम् उपदिष्टवान्, तादृशः महात्मा। अनन्तरं तस्मात् वसिष्ठात् ज्ञानं प्राप्तवान् तस्य पुत्रः, वसिष्ठस्य पुत्रः शक्तिः। शक्तिः स्वपुत्राय पराशराय एतत् ज्ञानं दत्तवान्। पराशरः स्वपुत्राय कृष्णद्वैपायन इति नामधेयाय पुरुषाय वेदान्ततत्त्वम् उपदिष्टवान्। अयं कृष्णद्वैपायनः द्वापरयुगस्य अन्तिमे आसीत् इत्युच्यते। सः उपनिषत्सु इदानीं तत्र कलिकालः आगमिष्यति, जनानां बुद्धिः मन्दा भविष्यति इत्यादिकं विचिन्त्य बहूनि कार्याणि कृतवान्। तत्र मुख्यं कार्यं भवति वेदः ततः पूर्वम् एकभूतः आसीत्, स एव ऋग् यजुः साम अथर्व इति रूपेण विभागं कृत्वा एकैकस्मै शिष्याय एकैकस्य वेदस्य रक्षणदायित्वम् अर्पितवान्। अनन्तरं सः यद् वेदान्ततत्त्वं पितुः सकाशात् अधिगतवान् तस्य वेदान्तशास्त्रस्य रक्षणाय किमपि कर्तव्यम् इति चिन्तयित्वा स किं कृतवान् इत्युक्ते उपनिषदः सन्ति। उपनिषत्सु बहूनि श्रुतिवाक्यानि परस्परविरुद्धानि भवन्ति। इदानीं पूर्वमपि आलोचनसमये दृष्टं, मनसः विषये कुत्रचित् एवम् उच्यते, मनसा न लभ्यते, कुत्रचित् उच्यते मनसा लभ्यते, एवं कुत्रचित् उच्यते सः ईश्वरः सगुणः, कुत्रचित् उच्यते निर्गुणः, कुत्रचित् उच्यते आत्मा एक एव, कुत्रचित् उच्यते बहवः सन्ति। एवं परस्परविरुद्धानि वाक्यानि सन्ति। तेषां वाक्यानाम् अर्थावगमनं कथं भवेत् लोकस्य इति विचारयन् कृष्णद्वैपायनः भगवान् वेदव्यासः लोकानुकम्पया जनानां बोधः भवतु इति अनुकम्पया एव ब्रह्मसूत्राणि रचितवान्। ब्रह्मसूत्रेषु किं वर्तते? वेदेषु उपनिषत्सु यानि वाक्यानि सन्ति तेषां कथम् अर्थः निर्णेतव्यः, तेषां तात्पर्यं किम् इति बोधयन्ति इमानि ब्रह्मसूत्राणि। आहत्य 55,500 555 सूत्राणि सन्ति। 555 इमानि सूत्राणि 4 अध्यायेषु विधृतानि सन्ति। प्रत्यध्यायं 4 पादाः। एवं आहत्य अग्रे भाष्यकारैः अत्र 92,100 अधिकरणानि अपि कल्पितानि। 192 अधिकरणानि सन्ति। एवं ब्रह्मसूत्राणि रचितवान्। वेदान्तशास्त्रस्य अपरः आधारभूतः ग्रन्थः भगवद्गीता, श्रीमद्भगवद्गीता अपि वेदव्यासेन एव प्रणीता। अतः वेदांत आचार्य प्रवरेषु वेदव्यासस्य अत्यन्तं महत्त्वं विद्यते। अतएव सर्वत्र मंगलश्लोकः एवम् उच्यते, वेदव्यास समारम्भां शंकराचार्य मध्यमाम्। यतोहि स एव प्रकरणग्रन्थादिकं प्रणीतवान्। अतः वेदव्यासस्य अनन्तरम् अत्यन्तं विशिष्टः भवति गौडपादाचार्यः। गौडपादाचार्यस्य नामादिकं न ज्ञायते। तर्हि गौडपादः इत्युच्यते खलु, कथम् इति चेत् अयं गौडदेशीयः आसीत्। एतदस्माकं भाग्यं, वयमपि तद्देशे जन्म प्राप्तवन्तः। गौडदेशीयः आसीत्। कुरुक्षेत्रस्य निकटे एकस्याः नद्याः तटे सः तपस्यायां लीनः आसीत्। तेन वेदान्ततत्त्वम् अधिगतम्। सः माण्डूक्यकारिका इति ग्रन्थं कृतवान्।
वेदान्तेषु अद्वैतमतोपस्थापने माण्डुक्योपनिषदः अत्यन्तं प्रामुख्यमस्ति। तत्र माण्डुक्योपनिषदः व्याख्यानभूताः इमाः कारिकाः भवन्ति। गौडपादस्य सकाशात् इदानीं गौडपादस्य कथा महती वर्तते, समयः अल्पः अस्ति। मया चिन्तितं 55 सामान्यतः आचार्याः अत्यन्तं प्रसिद्धाः सन्ति। 50 आचार्याणां कदाचित् न समाप्येत। अतः गौडपादात् पुनः गोविन्दभगवत्पादः इति गोविन्दपादेन एतत् तत्त्वम् अधिगतं। सः नर्मदायाः तटे तपस्यायां स्थितः आसीत्। गुरोः आज्ञया, गुरुः आज्ञां दत्तवान् गौडपादः, भवान् गत्वा तत्र नर्मदायाः तटे तपस्यायां स्थितः भवतु। तव सकाशे कश्चन शिष्यः आगमिष्यति, सः त्वत्तः एतत् तत्त्वम् अधिगमिष्यति। अतः गोविन्दभगवत्पादः तपस्यायां स्थितः। अयं गोविन्दभगवत्पाद एव शङ्कराचार्याणाम् आचार्याः भवन्ति। शङ्कराचार्यः गोविन्दभगवत्पादात् एतत् सर्वमपि तत्त्वं ज्ञातवान्। तदानीन्तनस्थितिः चिन्तनीया। तत्र बौद्धानां जैनानां च वैदिकधर्मविषये, वैदिकसिद्धान्तविषये अत्यन्तम् अनादरः, सर्वं खण्डितं दृश्यते। ये तावत् सनातनं मतम् अवलम्ब्य तिष्ठन्ति तेषु अपि परस्परविवादाः सन्ति। षण्मतानि तदा आसन्। केचन शक्तिपूजकाः, केचन गणपतिपूजकाः, केचन कार्तिकेयपूजकाः, शिवपूजकाः, सूर्यपूजकाः, विष्णुपूजकाः, एवं षण्मतानि। तेषु परस्परं कलहः आसीत्। बौद्धानां मतानि खण्डयित्वा कुमारिलभट्टप्रभृतिभिः मीमांसकैः कर्ममार्गः एव आश्रयणीयः इति वादः प्रसारितः। ज्ञानकाण्डस्य उपनिषदादिग्रन्थानाम् अत्यन्तम् अनादरः दृष्टः। तस्मिन् समये शङ्कराचार्यस्य अवतारः। एवं कश्चन कालः आगमिष्यति इति ज्ञात्वा एव मन्ये पूर्वतनैः आचार्यैः गोविन्दभगवत्पादः निलीय कुत्रचित् गोपनरूपेण स्थापनीयः इति नर्मदा तटे स्थापितः आसीत् इति अहं चिन्तयामि। अन्यथा एतत् तत्त्वं विलुप्तं स्यात्। अतः एवं स्थितौ शङ्कराचार्यः भगवान् समग्रं देशम् अटित्वा अद्वैततत्त्वं प्रतिष्ठापितवान्। तेन प्रस्थानत्रयस्य भाष्यं रचितं। प्रस्थानत्रयम् उपनिषत्, भगवद्गीता एवञ्च ब्रह्मसूत्राणि इति प्रस्थानत्रयम् इति उच्यते। वस्तुतः प्रस्थानत्रयम् इति केवलं व्यवहारः। सर्वैः अपि ग्रन्थैः तदद्वैततत्त्वमेव प्रतिपाद्यते। तथापि ग्रन्थाः भिन्नाः सन्ति इति कृत्वा प्रस्थानत्रयम् इत्युच्यते। तेषां भाष्याणि कृतानि अद्वैतपरतया। शङ्कराचार्याणां मुख्याः 4 शिष्याः। तत्र पद्मपादाचार्यः, अस्य सनन्दनः इति नाम आसीत्। पद्मपादाचार्यः अत्यन्तं प्रियशिष्यः आसीत्। सः शृङ्गेरी इति मठस्य प्रथम आचार्यः अभवत्। द्वितीयः भवति सुरेश्वराचार्यः। अयं काञ्ची मठस्य आचार्यः अभवत् इत्युच्यते। अस्य विश्वरूपः इति नाम आसीत् पूर्वं। तोटकाचार्यः गिरिः इति नाम्ना प्रसिद्धः आसीत्। अनन्तरं हस्तामलकाचार्यः इति, सः आनन्दगिरिः इति नाम्ना प्रसिद्धः आसीत्। एते कश्चन अग्नेः अवतारः, कश्चन वायोः अवतारः, कश्चन नारायणस्य अवतारः इत्येवं प्रसिद्धिः वर्तते। तत्र एतेषां विषये अपि बहु वक्तव्यमस्ति। तोटकाचार्यस्य कथां सामान्यं श्रावयामि। तोटकाचार्यः यदा आगतवान्, एतद् उच्यते यथा पूर्वम् आरम्भे उक्तं खलु दक्षिणामूर्तिः
सः किमपि अनुक्त्वा एव शिष्यस्य बोधोदयं कारयति। एवमेव शङ्करभगवत्पादाः अपि किमपि अनुक्त्वा किमपि अनुपदिश्य एव तोटकाचार्यस्य ज्ञानं सम्पादितवान् इति प्रसिद्धिः वर्तते। अनन्तरं हस्तामलकाचार्यः यदा अयमपि कश्चन विशिष्टः, अयं तु सर्वं ज्ञानं लब्ध्वा एव आगतवान् स्यात् इति भावयामि। यदा प्रथमवारं शङ्कराचार्येण दृष्टः, शङ्कराचार्येण पृष्टं भवान् कः, सः वदति अहम् आत्मा। अनन्तरं सः तोटकस्य अनन्तरं हस्तामलकस्य तथा विशिष्टग्रन्थाः न उपलभ्यन्ते। अथापि तोटकाचार्यस्य एकः ग्रन्थः अस्ति श्रुतिसमुद्धरणम् इति, प्रायः 80-उत्तर-100 श्लोकाः सन्ति, स्पष्टं न जानामि। हस्तामलकाचार्यस्तु केवलं 12 श्लोकान् रचितवान्, एकं स्तोत्रं। तत्रैव अद्वैततत्त्वम् अत्यन्तं विशिष्टरीत्या प्रतिपादितमस्ति। अनन्तरं पद्मपादाचार्यस्य विषये वक्तव्यं। पद्मपादाचार्यः शङ्कराचार्यस्य ब्रह्मसूत्रभाष्यस्य किञ्चित् व्याख्यानं करणीयम् इति सङ्कल्प्य ग्रन्थम् आरब्धवान्। पञ्चपादिका इति नाम्ना ग्रन्थः प्रसिद्धः। किन्तु केवलं सूत्रचतुष्टयस्य एव भाष्यं जातम्। किन्तु तथा वैशिष्ट्यं सूत्रचतुष्टयस्य व्याख्यानात्मकः ग्रन्थः स एव एकं प्रस्थानमिति प्रसिद्धम्। एतदेव विवरणप्रस्थानम् इत्युच्यते, पञ्चपादिका ग्रन्थः। एतत्तु न जाने कथम् अहम् अनन्तरं शृङ्गेरी मठस्य अयं स्वामी आसीत्, शृङ्गेरी मठस्य अनन्तर आचार्याणामपि अहं दृष्टवान्। ते सङ्कल्पं कुर्वन्ति एषः ग्रन्थः रचनीयः, किन्तु समाप्ति नैव भवति। बहुत्र मया दृष्टं। ये इदानीं ये शृङ्गेरी आचार्याः सन्ति तेषां ये परमगुरवः, तैः अपि ब्रह्मसूत्रभाष्यं ब्रह्मसूत्रशाङ्करभाष्यस्य व्याख्यानम् आरब्धमासीत्। तत्रापि केवलम् अध्यासभाष्यांशस्यैव तैः कृतं। तस्य जीवन्मुक्तभारती इति नाम्ना प्रकाशनमपि कृतमस्ति। पुनः तेषां ये गुरवः, तैः विवेकचूडामणि इति ग्रन्थस्य व्याख्यानं करणीयम् इति चिन्तितं। 7 श्लोकानामेव व्याख्या कृता। एवं शृङ्गेरी मठस्य एतत् ट्रेडिशन् अस्ति, न समापयन्ति ग्रन्थं, किन्तु तत्रैव विशिष्टाः ते। अनन्तरं सुरेश्वराचार्यस्य विषये वक्तव्यं। सुरेश्वराचार्यः शङ्करभगवत्पादादेव आदेशं प्राप्तवान्, त्वया मम ग्रन्थानां टीकादिकं रचनीयम् इत्युच्यते। यथा तत्र भगवान् रामकृष्णः विवेकानन्दस्य कृते दत्तवान् किमपि फॉर्मान् इत्युच्यते, अयं लोकशिक्षां दास्यति इति। तद्वत् सुरेश्वराचार्येण अपि फॉर्मान् प्राप्तमासीत्। अतः सुरेश्वराचार्येण भगवतः शङ्करस्य ग्रन्थानां व्याख्याभूताः केचन विशिष्टाः ग्रन्थाः रचिताः। तत्र बृहदारण्यकभाष्यवार्तिकम् इति विशिष्टः ग्रन्थः। अनन्तरं तैत्तिरीयभाष्यवार्तिकम्, एतत् उपनिषदः आश्रित्य ग्रन्थद्वयम्। अनन्तरं तत् दक्षिणामूर्तिस्तोत्रम् इति आरम्भे मया यः श्लोकः उक्तः, तत्र 8 श्लोकाः सन्ति। दक्षिणामूर्त्यष्टकस्य मानसोल्लासः इति नाम्ना काचन व्याख्या रचिता सुरेश्वराचार्येण एव। एतत् सम्पूर्णमपि सूत्रम् अद्वैततत्त्वं प्रतिपादयति, तस्य विशिष्टं व्याख्यानमस्ति मानसोल्लासः। अनन्तरं पञ्चीकरणम् इत्यपरः ग्रन्थः शङ्कराचार्याणां ग्रन्थे भेदद्वयं कल्पयितुं शक्यते। प्रस्थानत्रयभाष्यम्, अनन्तरं मन्दमतीनां कृते तत्र उपदेशसाहस्री, विवेकचूडामणिः, आत्मबोधः, शतश्लोकी, दशश्लोकी, अपरोक्षानुभूतिः, वाक्यवृत्तिः, लघुवाक्यवृत्तिः, एवं रूपेण बहवः लघु ग्रन्थाः रचिताः यत्र एतत् तत्त्वं प्रतिपादितम्। अनन्तरं तत्रापि ये अत्यन्तं मूढधियः वयं यथा स्मः तद्वत् तेषां कृते स्तोत्रादिकं कृतवान्। भवन्तः स्तोत्रं गीत्वा एव शान्ताः भवन्तु इति। अतः पञ्चीकरणग्रन्थस्य वार्तिकं कृतवान् सुरेश्वराचार्यः। अनन्तरं
नैष्कर्म्य सिद्धिः इति अपरः प्रसिद्धः ग्रन्थः। अयं ग्रन्थः उपदेशसाहस्रीम् आश्रित्य विरचितः इत्येवम् उच्यते। अनन्तरं बहवः आगताः। मण्डनमिश्रः एकः आसीत्। मण्डनमिश्रेण ब्रह्मसिद्धिः इति ग्रन्थः रचितः। किमर्थम् एतस्य ग्रन्थस्य नामोल्लेखः क्रियते इति चेत् मधुसूदनसरस्वती स्वग्रन्थे सिद्धित्रयस्य नामग्रहणं करोति। इष्टसिद्धिः ब्रह्मसिद्धिः इत्येवं रूपेण सिद्धित्रयं तत्र ब्रह्मसिद्धिः मण्डनमिश्रेण विरचिता। मण्डनमिश्रेण मीमांसाग्रन्थाः अपि बहवः रचिताः। भावनाविवेकः, विधिविवेकः, अनन्तरं वैयाकरणानाम् एकः सिद्धान्तः वर्तते स्फोटसिद्धान्तः। स्फोटसिद्धिः इति ग्रन्थः अपि मण्डनमिश्रेण प्रणीतः वर्तते। अनन्तरं विशिष्टः आचार्यः भवति वाचस्पतिमिश्रः। वाचस्पतिमिश्रेण ब्रह्मसूत्र भाष्याणां टीका रचिता सम्पूर्णस्य। भामती इति नाम तस्याः टीकायाः। अयं वाचस्पतिमिश्रः सर्वतन्त्र स्वतन्त्रः पदवाक्य प्रमाण पारावारिणः आसीत् इत्युच्यते। अर्थात् सर्वाणि शास्त्राणि जानाति स्म सः। सर्वेषु न केवलम् अन्येपि जानन्ति स्म, तत्र अस्माकं संशयः नास्ति, किन्तु येभिः सर्वेषु शास्त्रेषु ग्रन्थाः रचिताः सन्ति। सांख्यशास्त्रे सांख्यतत्त्वकौमुदी इति ग्रन्थः अस्ति। एवं तत्र स्फोटादिविषये तत्त्वबिन्दुः इति कश्चन विशिष्टः अयं मौलिकः ग्रन्थः एतेषाम् आचार्याणां। न्यायविषये न्यायवार्तिकतात्पर्यटीका इत्येवं बहुषु शास्त्रेषु एतैः ग्रन्थाः रचिताः। तत्र भामती ग्रन्थस्य कल्पतरुः इति व्याख्यानम् अमलानन्दस्वामिभिः कृतं। तस्य व्याख्यानं पुनः अप्पय्यदीक्षितमहोदयेन परिमल इति नाम्ना कृतमस्ति। अयम् अप्पय्यदीक्षितमहोदयः अपि अत्यन्तं विशिष्टः। एतैः शाङ्करभाष्यस्य टीकाद्वयं रचितम्। एकं परिमलः इति अद्वैतपरतया, अपरं श्रीकण्ठभाष्यम् इति ब्रह्मसूत्राणां भाष्यमस्ति। तत्र शिवाद्वैतं प्रतिपाद्यते। अप्पय्यदीक्षितेन तस्यापि टीका रचिता शिवक्रमणी दीपिका इति नाम्ना। अतः विशिष्टः विद्वान् एव आसीत्। मीमांसकशिरोमणिः आसीत्। अद्वैतस्य सिद्धान्तलेशसङ्ग्रहः इति महान् प्रकरणग्रन्थः रचितः। न्यायरक्षामणिः इत्यपि रचितः। एवम् अलङ्कारशास्त्रस्य ग्रन्थाः अपि सन्ति। एवं रूपेण अप्पय्यदीक्षितः अपि अत्यन्तं विशिष्टः। इतोपि द्वित्राणां जनानां नामानि अवश्यं स्वीकर्तव्यानि। विवरणम् अधिकं कर्तुं न शक्यते। पञ्चपादिका ग्रन्थस्य इदानीं ब्रह्मसूत्रभाष्यस्य पश्यन्तु। पञ्चपादिका इति एकं व्याख्यानं, भामती इति अपरं व्याख्यानं। पञ्चपादिका ग्रन्थमाश्रित्य विवरणम् इति प्रकाशात्मयति महोदयेन पञ्चपादिकायाः व्याख्यानं कृतं। तस्य अखण्डानन्द इति आचार्येण तत्त्वदीपनम् इत्यपरं भाष्यं कृतं। पुनः विवरणप्रकाशिका इति विवरणस्य टीकान्तरं नृसिंहाश्रमेण कृतम्। आनन्दपूर्णः इति कश्चन आचार्यः आसीत्। अयमपि पञ्चपादिका ग्रन्थस्य टीकां कृतवान् इति उच्यते। ग्रन्थः लभ्यते वा न वा इति मम ज्ञानं नास्ति। अद्वैतिनः आचार्याः सन्ति वक्ष्यन्ति। अयम् आनन्दपूर्णः अन्येन कारणेन विश्रुतः अस्ति। श्रीहर्षः इति अपरः कश्चन विद्वान्। सः खण्डनखण्डखाद्यम् इति ग्रन्थं रचितवान्। तत्र वितण्डावादमाश्रित्य केवलम् अन्येषां मतानि खण्डितानि, स्वमतं किमपि न प्रकाशितं। तस्य विद्यासागरी इति नाम्ना टीकां कृतवान् अयम् आनन्दपूर्णः। एतादृशरूपेण एव चित्सुखाचार्यः तत्त्वप्रदीपिका इति नाम्ना अपरं ग्रन्थं कृतवान्। तस्य वैशिष्ट्यमस्ति खण्डनखण्डखाद्ये केवलं खण्डनमस्ति, चित्सुखाचार्येण स्वमतमपि प्रतिष्ठापितं। पुनः चित्सुखाचार्यस्य ग्रन्थानामपि टीकादिकमस्ति। तत्र अस्माकम् आचार्याः सन्ति, नागराजभट्टमहोदयाः पूर्वमत्रैव आसन्। तैः तस्य एकस्य चित्सुखाचार्यकृततत्त्वप्रदीपिका ग्रन्थस्य अप्रकाशितस्य कस्यचन भाष्यस्य सम्पादनं सद्यः कृतमस्ति, केवलं ज्ञानार्थम्। अनन्तरं मधुसूदनसरस्वती अपि स्मर्तव्यः अस्मिन्नेव क्रमे। सः अद्वैतसिद्धिः इति ग्रन्थं रचितवान्। द्वैतिभिः मध्वाचार्यपरम्परायां
न्यायामृतम् इति एकः ग्रन्थः कृतः। न्यायामृतग्रन्थे अद्वैतस्य खण्डनमासीत्। तस्य खण्डनपरकम् अद्वैतसिद्धिः इति ग्रन्थं कृतवान्। गूढार्थदीपिका इति नाम्ना गीतायाः व्याख्यानं कृतवान्। अत्र इदं वैशिष्ट्यं, गूढार्थदीपिकायां षष्ठाध्याये योगसूत्राणां प्रायः उपपञ्चाशानां योगसूत्राणां व्याख्यानं करोति। तत्र अद्वैत अविरोधेन एवम् एकं विशिष्टमस्ति तेषां। पुनः अत्यन्तं भक्ताः अपि आसन्। तत्र तेषां गीताव्याख्याने श्लोकत्रयं भक्तिपरकम् अत्यन्तं प्रसिद्धमस्ति। एवं अन्ये बहवः आचार्याः सन्ति। सर्वेषां विवरणम् अत्र कर्तुम् एतावता अल्पेन कालेन कर्तुं न शक्यते। अहमपि अत्यन्तं मूर्खः अस्मि, किमपि न जानामि, वेदान्ते मम प्रवेशः नास्ति। अतः यावत् मया श्रुतं पूर्वं गुरुभ्यः किञ्चिदिव दृष्टं तदेव अत्र श्रावितं। प्रश्नाः सन्ति चेदपि उत्तरं दातुं शक्नोमि वा न वा इति न जाने। अतः पूर्वमेव क्षमां याचित्वा विरमामि। प्रश्न नास्ति। पञ्चनिमेषं लघु लघु प्रश्नाः कुर्वन्तु। महाराजपादान् प्रति एकः प्रश्नः आसीत्। संक्षेपेण ब्रवीमि छात्राणां कृते। प्रायशः काव्यशास्त्र काव्यालङ्कारशास्त्रपाठारम्भे एवं श्रूयते चतुर्वर्ग फलप्राप्ति सुखाद अल्पज्ञामपि। अपरं च काव्यामृतरसास्वाद ब्रह्मास्वाद सहोदर इति। एतेषां वचनानां यदि संक्षेपेण सरसतया च किञ्चित् उच्यते अत्र भवद्भिः। मोक्षप्राप्तिः ब्रह्मज्ञानादेव इति कथमपि अस्य विरोधः केनापि कर्तुं न शक्यते, नापि क्रियते। तस्मात् काव्यशास्त्रादीनां यदि काव्यशास्त्रे कथमपि ब्रह्म प्रतिपादकत्वं स्यात्, साक्षात् तु महावाक्येनैव ज्ञानं भवेत्। तथापि तत् पोषकत्वेन प्रयोजकत्वेन यदि कथञ्चित् साहाय्यं स्यात् तर्हि वयं स्वीकर्तुं शक्नुमः। अपि च रामायणादीनां पाठेन पुण्यम् अथवा यदि पुण्यजनकत्वेन यदि पाठादिकं न क्रियते तर्हि चित्तशुद्ध्यादिकम् एवं रूपेण यदि व्युत्पत्तिः स्यात्, चित्तशुद्धिः मनसः एकाग्रता, तर्हि मोक्षपरता स्यात् इति मोक्षस्य विषये वक्तुं शक्नुमः। अन्यत् सुखं वर्तते तत्तु तत्र प्रतिपादनस्य आवश्यकता एव नास्ति। केवलम् एतेषां परम्परया एव मोक्षसाधकत्वम् अङ्गीकर्तुं शक्यते। सहोदरः न तु साक्षात्। इदानीं श्री सौविक् विश्वासः स्वविषयम् उपस्थापयति। सः झाग्राम राजमहाविद्यालयस्य सः अध्यापकः। तस्य विषयः अद्वैतवेदान्ते विवर्तः परिणामश्च। नमः गुरुभ्यः, नमः सर्वेभ्यः महाराजपादेभ्यः, नमः सर्वेभ्यः वरिष्ठेभ्यः। कनिष्ठानां कृते मम हार्दिका शुभेच्छा। अद्य मम विषय अद्वैत वेदान्ते विवर्त परिणामश्च। एतत् विषयम् आश्रित्य बालानां कृते किञ्चित् वदिष्यामि। अद्वैत वेदांत दर्शने विवर्त परिणाम नामधेयं तत्त्वद्वयमिदं गुरुस्थानम् अधिकरति।
अस्माभिः सर्वैः अवज्ञातं यत् सामान्यतया अद्वैत वेदांती विवर्तवादी न तो परिणामवादी। तस्मात् का नाम परिणाम को वा विवर्तः अस्मिन् विषये लक्षणमेव स्मर्तव्यम्। परन्तु तत्पूर्वं किंचित अवधेयम् अस्ति। किं भवति? कार्यकारण संबंध विचारे अयं विषय प्रासंगिक। प्राथमिकतया वक्तव्यं यादृशं कारणं तस्मात् कारणात् तादृशमेव कार्यं यदि उत्पद्यते स तु परिणामः। कार्यं तस्य कारणस्य विकाररूपेण परिणामते। अतः अचेतनात् जडात् कारणात् अचेतनं जडं द्रव्यं समुत्पद्यते, चेतनात् चेतनं च। किन्तु यदि यादृशं तस्मात् कारणात् अतादृशं कार्यम् उत्पन्नम् इति लक्ष्यते तर्हि अद्वैत वेदांत नये स तु विवर्तः। यथा चेतनात् पूर्णनाभात् अचेतनं पूर्णनाभजालं समुत्पद्यते। अस्यापि विचारस्य कः प्रसंगः? तत्र उत्तरं चेतनं ब्रह्म अचेतनस्य जडस्य जगत न केवलं उपादान कारणम् अपि च निमित्त कारणम् अपि च उपादान कारणम्। कथं चेतनं ब्रह्म अचेतनस्य जड़ जगतः उपादान कारणम् इति प्रश्न स्वाभाविक। तत्र इदं विवर्ततत्त्वं व्याख्यातम्। तत्र श्रुतिवचनमपि आम्नातम्। जठोर्ननाभो सृजते गृह्णते च यथा स्वतो पुरुषात् केशलोमानि तथाक्षरात् संभवति इह विश्वम्। वेदांत सारे आचार्येण सदानंद योगीन्द्रेण परिणाम लक्षणम् उक्तम्। कस सतत्वतो अन्यथा प्रथा विकार इति उदीरित इत्युदीरित। अत्र विकार इति पदेन परिणाम एव विवक्षित। परिणामे कार्यद्रव्यस्य प्राप्तधर्मस्य विनष्टि भवति, नवधर्मस्य उत्पत्ति भवति। तथा चोक्तं वैयासकीय योगभाष्ये अवस्थितस्य द्रव्यस्य पूर्वधर्म निवृत्तौ धर्मान्तरोत्पत्ति परिणामः। वेदांत परिभाषायामपि धर्मराजध्वरेन्द्रेण परिणाम लक्षणम् उक्तम्। परिणाम नामोपादानो समसत्ताको कार्यापत्तिः। अत्र परिणाम भवति उपादानो समसत्ता विशिष्टं कार्यम्। उपादानो नाम कारणम्। दिङ्मात्राणि उदाहरणानि दुग्धस्य परिणाम दधि, मृत्तिकाया परिणामः घट, सुवर्णखण्डस्य परिणामः अलङ्कारः। जुक्तिदीपिकायामपि परिणामलक्षणम् उक्तम्। जहद् धर्मान्तरं पूर्वमुपादत्ते जदा परं तत्तात् प्रच्युतो धर्मी परिणाम स उच्यते। अतः को नाम विवर्तः उक्त लक्षणं वेदान्तसारे। अतत्ततो अन्यथा प्रथा विवर्तो
इत्युदारितः। अस्यार्थो यद् द्रव्यं स्वरूपेण भिन्नं न भूत्वा भिन्नतया प्रतीयते तद् द्रव्यस्य भिन्न रूपेण अवस्थिति विवर्त इति उच्यते। विद्यारण्य मुनिना पंचादश्याम् उक्तम् अवस्थान्तरापत्तिरेकस्य परिणामिता स्यात् क्षीरं दधि मृत्कुम्भः सुवर्णं कुण्डलं यथा अवस्थान्तराभाणं तु विवर्त रज्जु सर्पवत्। अतः विवर्त नाम वस्तुनः अवस्थान्तरं न तु तत्तान्तरम्। विवर्ते अपि परिणामवत् द्रव्यस्य पूर्वधर्मं विनश्य नवधर्म जायते इति प्रतीयते, परं तत्तु न सत्यम्। केवलम् आभासमात्रम्। विवर्तस्य उदाहरणं भवति रज्जौ सर्पज्ञानम्। अत्र रज्जु सर्परूपेण प्रतीयते, परं तत्ततः रज्जौ कोऽपि विकार न जायते। प्राप्त धर्मस्य नाशः नवधर्मस्य उत्पत्ति च विवर्तः। अत्र रज्जः प्राप्त धर्म भवति सूत्रमयता। सा सूत्रमयता सर्पस्य चलत्यादि धर्म रूपेण न परिवर्तते परिणमते वा। अत्र रज्जुं व्यतिरिच्य सर्पस्य कापि पृथक् सत्ता न संभवति। रज्जु सत्ते सर्पसत्ता भवति। वेदांत परिभाषायाम् उक्तं विवर्त लक्षणं विवर्त नाम उपादानो विषम सत्ताक कार्यापत्ति। अत्र विषम सत्ता इत्यनेन अवस्थान्तर प्राप्तिरेव विवक्षिता। अनेन विवर्ततत्वेन एव अद्वैत वेदान्तिभिः जगतः मिथ्यात्वं ब्रह्मैकत्वं च मंडितम्। अद्वैत वेदान्ते जगत् ब्रह्मणि अधिष्ठितम्। अतः जगत पृथक् सत्ता न भवति। ब्रह्मैव जगत उपादान कारणं निमित्त कारणम् इति उभयमेव। जत सच्चिदानंद रूपं ब्रह्म विना किमपि तत्त्वं न स्वीक्रियते। विवर्तवादे कार्यस्य कारणातिरिक्त सत्ता नास्ति। यथा अध्यस्त वस्तुनः अधिष्ठानातिरिक्त सत्ता नास्ति। अत्र कारणात् कार्योत्पत्ति व्याख्याने अपरम अपि तत्त्वं विशेषेण अवधेयम्। चेतनं ब्रह्म जगद्रूपेण विवर्तते न परिणमते। परिणामे कारणस्य विकार भवति कार्योत्पत्तौ न तु विवर्ते। विवर्ते कार्ये प्रकृत्या कारणस्य कोऽपि विकार न भवति। पुनश्च कार्यनाशे कारणं कार्ये एव विलीयते। यथा विलुप्तम् न विलुप्तम् कार्यं कारणे विलीयते न तु कारणं क्षमताम्। यथा प्रातिभाषिकं वस्तु रज्जु सर्पादिकं तत्तत् अधिष्ठाने एव विलीनं भवति। यथा ऊर्ध्वनाभ सृजते गृह्णते च। अस्य जगतः उत्पत्तिः स्थितिः विनाशश्च ब्रह्मण एव कारणात् भवति। अतएव उक्तं जन्माद्यस्य जतः इति सूत्रे। तथा च श्रुतिवचनम् अस्य सूत्रस्य जतो वै इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्ति अभिसंविशन्ति तत् विजिज्ञासस्व तत् ब्रह्म इति। एतदेव। धन्यवादः।
पञ्चनिमेषं टिप्पणीं करोतु। किं तत् ब्रह्मस्वरूपं যত জগৎ উৎপত্তি জগৎ তো দুঃখ রূপম आम् किं ब्रह्म दुःख रूपम ब्रह्म आनंद रूप आनंद स्वरूपम किं तत्र प्रमाणम किं तत्र श्रुतिवचनम ब्रह्म आनंदात् श्रुतिवचनम् अस्ति त्वैत्वर्य श्रुति मन्ये आनंदात् आनंदात् एव जत खल्वनि भूतानि जीवानि जायन्ते तेन जातानि जीवन्ति जत पर्यन्ति अभिसंविशन्ति तत् पुनः सत्यं ज्ञानमनन्तं ब्रह्म श्रुतिवाक्यं भवति किन्तु যতবা ইমানি ভূতানি জায়ন্তে তত পরমেব অয়ং মন্ত্র উল্লেখনীয় আনন্দাদ্বৈব খলু ইমানি ভূতানি জায়ন্তে আনন্দেন জাতানি জীবন্তি আনন্দং প্রয়ান্তি অভিসংবিশন্তি এতদেব বাক্যং প্রমাণম ইদং জড়ং জগৎ যস্য উপাদান কারণং নিমিত্ত কারণং চ উভয়মেব সচ্চিদানন্দ রূপং নিত্য শুদ্ধ বুদ্ধ মুক্ত স্বরূপং চৈতন্য রূপং ব্রহ্ম এব এবং তথা চ প্রলয়কালে যদা জগৎ নাশো ভবতি তৎ কুত্র গচ্ছতি ইদং জগৎ ব্রহ্মে বিলীয়তে ব্রহ্মণি বিলীয়তে অতএব উৎপত্তো ন কারণস্য কাপি হানি স্বরূপ হানি জগৎ উৎপত্তো ব্রহ্মণ कापि स्वरूप हानि न भवति प्रलयकाले यदा जगत् पुनश्च कारणे विलीनं भवति तदापि किं तस्य हानि न भवति नहि वृद्धिर्भवति हानोपादान रहितं ब्रह्म न वा उपाधिभूतमेव एव अस्य सार्थकता नास्ति यत् तत्र विनाशो अस्ति उत्पत्तिर्वा किं भवति निराकारो निरवयस्य ब्रह्मण कथम उपचय अपचय भवितुमर्हति न भवितुमर्हति वस्तुतः किं जगत सृष्टि वस्तुतः नास्ति जगत सृष्टि नास्ति केवलम अध्यस्तम तत्र अध्यस्तमेव ब्रह्मणि अध्यस्तम इतपूर्वं मया डॉक्टर राकेश दास महोदयाय अतीव धन्यवादं ज्ञापयामि यत् येन प्रकारेण वेदान्तीनां तत्र क्रमः विन्यस्तः यद्यपि तत्र क्षुधा जायते पञ्चपञ्चाशत् तत्र क्षुधा जायते तथापि अस्माकम् एतद्विषये समीचीनम् एतत् यत् भवता प्रोक्तं अतीव साधु एव तालिबानं कुथं सामकरणाय अथवा उत्साहप्रदानाय प्रश्नो भवति अन्तिमप्रश्न केवलं संयोजनं यत् महता यत्नेन प्रयासेन अत्र भवता राकेशो महोदयेन एषा तालिका प्रस्तुता परम्परा वर्णना कृता तत्र ब्रह्मसूत्रमध्ये ये पूर्वाचार्याः उल्लिखिता तेषां नामानि अपि यदि संक्षेपेण तत्र योजितानि तदा सुन्दरतरं भवेत् यद्यपि स्वजातीय भेदः नास्ति तथापि स्वगत भेदम् अङ्गीकृत्य अहम् अत्र प्रश्नं कर्तुम् इच्छामि परिणामवादः शौरिकमहोदयेन उक्तः परिणामस्य उदाहरणं दत्तं दुग्धात् दधि परन्तु नैयायिकाः तत्र विलक्षणतेजस्संयोगात् परमाणुवन्तं संयोगनाशादिकम् अङ्गीकृत्य पुनः दध्यारम्भकपरमाणुसंयोगः द्वनकादिकं वदन्ति तदा आरम्भवादः अयं न तु परिणामवादः तर्हि परिणामवादस्य वास्तविकम् उदाहरणं किं स्यात् इति मम प्रश्नः किं भवति अयमेव परिणाम दुग्धस्य दधिरूपेण कुत्र युक्तिदिशा अद्वैत मते
सत्ता त्रैविध्यमस्ति। पारमार्थिक सत्ता, प्रातिभासिक सत्ता, व्यावहारिक सत्ता। पारमार्थिक सत्ता भवति ब्रह्म। किं पारमार्थिक सत्ता का आसीत्? जस्य त्रिकालेन बाध न भवति। व्यावहारिक सत्ता का आसीत्? केवलं पारमार्थिक सत्तया जस्य बाध भवति। प्रातिभासिक सत्ता का व्यावहारिक सत्तया जस्य बाध भवति। दुग्धं दधि च उभयमेव व्यावहारिक सत्ता। किं भवति? ब्रह्मज्ञानेन व्यावहारिक सत्या बाधते। दुग्धं दधि इति द्वयस्य विषयस्य ज्ञानं केवलं ब्रह्मज्ञानेन एव बाधते, अन्य किमपि ज्ञानेन न बाधते। अन्तिमः प्रश्नः अत्र भवता उक्तं साधारण सामान्येन एवं न तु अवगतं मन्ये अवगतम् इति भवता अभिप्रेतमासीत्। अवगतम् अद्वैत वेदान्ती विवर्तवादी न तु परिणामवादी। किम् अद्वैत वेदान्ते परिणाम सर्वथा निराकृत? न सृष्टिकार्ये परिणाम स्वीकृत एव। जगत्सृष्टौ मायाया परिणाम। माया तत्र द्वार कारणम्। माया द्वार कारणम्। स्पष्टतया व्याख्यातं संग्रह रूपेण सिद्धान्तलेश संग्रह ग्रन्थे अपदीक्षितम्। तर्हि समापनमिदं करिष्यामि। वेदान्तसारे उक्त लक्षणं परिणाम नाम किं भवति? उपादान समसत्ता। तर्हि दुग्धस्य सत्या व्यावहारिक, दधनोऽपि सत्या व्यावहारिक। एतस्मात् कारणात् दुग्धस्य परिणामः दधि। तर्हि आरम्भवादः कोऽपि नास्ति इति आगतम्। गतसत्रस्य अन्ते एकं वाक्यम् अर्धम् उक्तमासीत्। काव्यं शास्त्रं हन्यते काव्येन, काव्यं गीतेन हन्यते। तस्य द्वितीयपादः इदानीं अतः अधः बेल् फयर् मध्ये एव सर्वैः गत्वा भोजनं कर्तव्यं। तत्र व्यवस्था वर्तते। अत्र पुनः 1:30 तृतीयसत्रस्य आरम्भः भविष्यति। तदर्थं तत्पूर्वमेव सर्वे अत्र समागच्छन्ति।